ନମସ୍କାର, ଜୟ ଜଗନ୍ନାଥ। ମୁଁ ଇତିଶ୍ରୀ ଆଉ ଆଶା କରୁଛି ଆପଣମାନେ ସମସ୍ତେ ଭଲରେ ଥିବେ, ଖୁସିରେ ଥିବେ ଆଉ ତା ସହିତ ପୁରା ବିନ୍ଦାସରେ ଥିବେ। ମୁଁ ଆଜି କେଉଁ ଟପିକ୍ରେ ଭିଡ଼ିଓ ଆପଣମାନଙ୍କ ପାଇଁ ମୁଁ ଆଜି ଗୋଟେ ଲଙ୍ଗ୍ ଭିଡ଼ିଓ ମୁଁ ନେଇ ଆସିଛି। ମୁଁ ଜାଣିନି ଆପଣମାନଙ୍କୁ ସେ ଭିଡ଼ିଓ ଭଲ ଲାଗିବ କି ନାହିଁ। ଯଦି ଭଲ ଲାଗିଥାଏ, ମୋତେ କମେଣ୍ଟ ବକ୍ସରେ ନିହାତି ଜଣାଇବେ। ଫାଇନାଲି ଆପଣମାନେ ମାନେ କହୁଥିବେ କି ଇତିଶ୍ରୀ କାହିଁ ବ୍ଲଗ୍ ଆଣୁନାହାନ୍ତି। ଫାଇନାଲି ଆଜି ମୁଁ ବ୍ଲଗ୍ ନେଇ ଆସୁଛି। ଆଜି କେଉଁ ବ୍ଲଗ୍ ଆଣୁଛି, ଆପଣମାନେ ତ ଥମ୍ବନେଲ୍ ଦେଖିକି ହିଁ ଜାଣିପାରୁଥିବେ ମୁଁ ଆଜି କେଉଁ ଟପିକ୍ରେ ମାନେ ବ୍ଲଗ୍ଟା ଆଣୁଛି। ଆଉ ଯଦି ଆପଣ ବୁଝିପାରୁନାହାନ୍ତି, ମୁଁ ତାହେଲେ କହିଦେଉଛି ଆପଣମାନଙ୍କୁ। ଯେହେତୁ ଆଜି ଆମର ମାନେ ଗ୍ରହ ଶାନ୍ତି ପୂଜା ଆମର ଘରେ ହେଉଛି, ସେଥିପାଇଁ ଆମେ ପୂଜା ପାଇଁ ପୁରା ପ୍ରସ୍ତୁତ ହେଇଗଲୁଣି। ଆଉ କିଛି ସମୟ ପରେ ଭାଇନା ବି ଆସିକି ଘରେ ପହଞ୍ଚିଯିବେ। ଆଉ ସେଥିପାଇଁ ମୁଁ କହିଲି, ଆଉ ଯେହେତୁ ଘରେ ପୂଜା ହେଉଛି, ସେଥିପାଇଁ ମୁଁ ଟିକେ ବ୍ଲଗ୍ଟା କରିଦେବି ବୋଲି ସେଥିପାଇଁ ମୁଁ ବ୍ଲଗ୍ କରୁଛି। ଆଉ ଏବେ ଚାଲନ୍ତୁ ଷ୍ଟାର୍ଟ କରିବା ଆମର ପୂଜା କେମିତି ହେଉଛି। ତ ଫଟାଫଟ ଡେରି କରନ୍ତୁନି। ଆମ ଚ୍ୟାନେଲକୁ ଯେଉଁମାନେ ନୂଆ ଆସୁଛନ୍ତି, ସର୍ବପ୍ରଥମେ ଆମ ଚ୍ୟାନେଲକୁ ଲାଇକ୍, ସେୟାର, ସବସ୍କ୍ରାଇବ୍ କରିଦିଅନ୍ତୁ। ଦେଖିବେ ସୁନ୍ଦର ସୁନ୍ଦର ଆଗକୁ ଭିଡ଼ିଓ ଦେଖିବାକୁ ନିହାତି ଭାବରେ ମୁଁ ଆଣିବି। ଆଉ ଚ୍ୟାନେଲକୁ ଯେଉଁମାନେ ନୂଆ ଆସୁଛନ୍ତି, ପ୍ଲିଜ୍ ଟିକେ ସବସ୍କ୍ରାଇବ୍ କରିଦିଅନ୍ତୁ। ଚାଲନ୍ତୁ, ଆମେ ଏବେ ବର୍ତ୍ତମାନ ପୂଜା ଷ୍ଟାର୍ଟ କରିବା। ବର୍ତ୍ତମାନ ଆମର ପୂଜା ଷ୍ଟାର୍ଟ ହେଇଗଲାଣି। ଆମର ଶଙ୍ଖ ଫୁଙ୍କା ଚାଲିଛି ବର୍ତ୍ତମାନ, ଆପଣମାନେ ଦେଖୁଥିବେ। ସଜାଡ଼ି ଦବୁ ହେଲା, ଆଉ ସେଠି ଝୁଣା ଲଗେଇବୁ। ଇତିମୟୀ, ତୋ ନାଁଟା କଣ? ରୀତିମୟୀ ଦାସ। ରୀତି। ସେ ରୀତିମୁଗ୍ଧା ଆଉ କଣ? ରୀତିମୁଗ୍ଧା, ରୀତିମୟୀ। ରୀତିମୟୀ ତମର ହେଲା, ରୀତିମୁଗ୍ଧ ଗୋଟେ ନା? ହଁ, ରୀତି। ଏବେ କଣ ତମ ନାଁଟା? ରୀତିମୟୀ। ରୀତିମୟୀ ଦେବୀ ହାସିତେ ହେ ପୂଜା କର୍ମାନି ସପରିବାର ଯଜମାନ ଶ୍ରେଷ୍ଠ କର୍ଣ୍ଣାର୍ଥେ ହସ୍ତେ ନ ବଟୁକ ଗ୍ରହଣ ବିନିଯୋଗ। ବର୍ତ୍ତମାନ ଭାଇନା ଆମର ନାଁ ପଚାରୁଥିଲେ ଯେ ଆମ ଦୁଇ ଭଉଣୀଙ୍କର ଗୋଟାଏ ନାଁ, ତ ଜାଣିପାରୁନାହାନ୍ତି। ଆଉ ହୃଦୟସ୍ତୁ ଜନାର୍ଦନ। ସେମ୍ ସେମ୍ ନାଁ ଅଛି, ସେମ୍ ସେମ୍ ଦେଖିବା ପାଇଁ ବି। ପାଣି ଆଉ ଟିକେ ପକେଇ ଦିଅ, ନାଗିଯିବ। ନାଇଁ, ଠିକ ଅଛି, ଆଉ ପକେଇବା ଦରକାର ନାହିଁ। କାହିଁକିନା ଶୁଖୁଲା ହେଲେ ଚନ୍ଦନଟା ନାଗିବନି। ସୁନ୍ତଳି ଛନ୍ଦ ଶ୍ରୀ କୁର୍ମ ଦେବତା ଅନନ୍ତ ବୀଜଂ ପୃଥିବୀ ଶକ୍ତି ଆସନ ଶୁଦ୍ଧ ବିନିଯୋଗ। ଘଟ ପୂଜା ଚାଲିଛି ତ। ଲୋକା ଦେବୀ ତ୍ୱं ବିଷ୍ଣୁଧୁତା ତ୍ୱं ଚ ଧାରୟମଂ ଦେବୀ ପବିତ୍ରଂ କୁରୁ ଚାସନಂ ଅପସର୍ପନ୍ତୁ ते ଭୂତ ଯେ ଭୂତ ଭୂମି ସଂସ୍ଥିତା ଯେ ଭୂତ ସରୀସୃପା ଅପସର୍ପନ୍ତୁ ते सर्वे ପୂଜା କର୍ମ। ନବଗ୍ରହ ପୂଜା ଚାଲିଛି ଆଉ। କୁର୍ଜାତେ एष ते आधारसत्त्वे नमः, तुणाय नमः, इतिच्छा नमः, रंगरमस नमः, तन्तमस नमः, पुष्टिक्षेत्र ନମଃ, ବସିକି ମନ୍ତ୍ର ପଢୁଛନ୍ତି। ନମଃ, ବହ୍ନିମଣ୍ଡଳାୟ ନମଃ, ଚନ୍ଦ୍ରମଣ୍ଡଳାୟ ନମଃ, ଦ୍ୱାଦଶ କଳାତ୍ମନେ ସୂର୍ଯ୍ୟମଣ୍ଡଳାୟ ନମୋ ନମଃ। ଜଳବିମ୍ବାୟ ବିଦ୍ମହେ ମୀନରୂପାୟ ଧୀମହି ତନ୍ନୋ ଭୂ ପ୍ରଚୋଦୟାତେ। ଜଳବିମ୍ବାୟ ବିଦ୍ମହେ ମୀନରୂପାୟ ଧୀମହି ତନ୍ନୋ ଭୂ ପ୍ରଚୋଦୟାତେ। ଓମ ଅୟଂ ଆରମ୍ଭ କର୍ମାୟ ଶୁଭାୟ ଶୁଭಂ ଭବତୁ, ଶୁଭାୟ ଶୁଭಂ ଭବତୁ, ଶୁଭାୟ ଶୁଭಂ ଭବତୁ। ଓମ ଗଙ୍ଗା ସିନ୍ଧୁ ସରସ୍ୱତୀ ଯମୁନା ଗୋଦାବରୀ ନର୍ମଦା କାବେରୀ ସରଜୁର ମହେନ୍ଦ୍ର ତନୟା ଚର୍ମାନୁତେ ରେଣୁକା କ୍ଷିପ୍ରା ଭଗବତୀ ମହାସୁର ନଦୀ ଚିତ୍ରୋତ୍ପଲା ଗଣ୍ଡୁକୀ ପୁଣ୍ୟା ପୁଣ୍ୟ ଜଳା ସମୁଦ୍ର ସହିତ କୁର୍ବନ୍ତୁ ତେ ମଙ୍ଗଳ। ନିବ ସୁଶାନୁ ସହସ୍ରଦକ୍ଷିଣ ଧାରା ବୟସ୍ପତି ପୁନର୍ବାଂ ବିଶଦାଦୈः ହିରଣ୍ୟଗର୍ଭ ସମବର୍ତ୍ତତାଗ୍ରେ ଭୂତସ୍ୟ ଜାତ ପ୍ରତ୍ୟେକାसीत् ସଦାଧାରं ପୃଥିବୀं ଗାମୁତେ ମାं କସ୍ମଦେवाय हविषा विधेम। ओम नमः पर्णाय च नमः पर्ण सदाय च नमः शुक्रुभ्यो धनस्कृभ्यो नमः क्रिकेभ्यो वितनिकेभ्यो नमो नमः। अत्राणि स्थाली मनसुन्नमाना मादपत्राणि सदुघानधेनु सनसपत्रोन प्रियानभिः रसन्दनाभिः रदत्माता। ଚନ୍ଦନ ସିନ୍ଦୁର ମରା ଜାଫୁଲାନି ହେଉଛି ଆମର। ଜାଫୁଲା ଯୋଉ କଳସୀ ପୁଷ୍ପାୟ ବସିଛି ଚ ପୂଜା ପାଇଁ। ପୁଷ୍ପିନି ଚନ୍ଦନ ବୃହସ୍ପତି ସିନ୍ଦୁର ମରା ହେଉଛି। ପଶ୍ଚାତାନି ମୁଞ୍ଚତ ହଂସଃ ପୂର୍ଣ୍ଣାଦବି ପରାପତ ସପର୍ଣ୍ଣା ପୁନରାପତ। ମୁଁ ତ ଆଗରେ ବସିଛି, ଆପଣମାନେ ତ ଦେଖୁଥିବେ ମୋତେ। ଆଉ ମୁଁ ଆଉ କଣ କହିବି? କ୍ରତୁ ଓମ୍ ଯଜ୍ଞୋପବୀତଂ ପରମ ପବିତ୍ରଂ। ମୁଁ କହିଲି ଆପଣମାନେ ସମସ୍ତେ ଭିତରେ ବସନ୍ତୁ, ମୁଁ କ୍ୟାମେରା ପାଖରେ ହିଁ ବସିବି। ଆଉ ଯଜ୍ଞୋପବୀତଂ ବଲମସ୍ତୁ ତେଜଃ। ଆଉ ରଖିଦେଲ ବୋଲେ। ଓମ୍ କାଣ୍ଡତ କାଣ୍ଡତ ଯାହାହେଲେ ମା ପୁରୋହନ୍ତେ ରଖିଦେଇକି ଆସେ, ସିନ୍ଦୁର ପୁରୁଷା ନହେଲେ ଢାଳି ହେଇଯିବ। ପୁରୁଷେଶ୍ୱରୀ ଏବାନୁଦ୍ରୁବେ ପତେନୁ ସହସ୍ର ଶତେନ ଚ ବଦରୀକଣ୍ଟକୀକାରୀ ମମ ଶତ୍ରୁ କ୍ଷୟଙ୍କରୀ ବଦରୀ ବର୍ଧତେ ନିତ୍ୟଂ ଆୟୁର୍ପ୍ରଜ୍ଞಂ ରସୋବଲଂ। ଓମ୍ ଶିଷ୍ୟସ୍ତେ ଲକ୍ଷ୍ମୀଶ୍ଚ ପତ୍ନ ଅહોରାତ୍ରେ ପାର୍ଶ୍ୱ ନକ୍ଷତ୍ରାणि वसो मम। ओम गणपति देवाय नमः। मावयामि अत्र गच्छ। କ୍ୟାମେରା ପାଖରେ ବସିବାର ମାନେ ହେଉଛି କି ତ ବହୁତ ଲଙ୍ଗ୍ ଭିଡ଼ିଓ ହେଇଯିବ ନା, ମଝିରେ ମଝିରେ ମୋତେ ଟିକେ ବନ୍ଦ କରିବାକୁ ପଡ଼ିବ କ୍ୟାମେରା, ସେଥିପାଇଁ ମୁଁ କ୍ୟାମେରା ସାମ୍ନାରେ ବସିଲି। ଆଉ ଓମ୍ ଇନ୍ଦ୍ରାଦି ଦସ୍ତିଗୋପାଲେଭ୍ୟ ନମଃ। ମୁଁ ନ ବସିଲେ ଆପଣମାନେ ଖୋଜିବେ, କହିବେ ଇତିଶ୍ରୀ କୁଆଡ଼େ ଗଲା। ଗ୍ରାମ ଦେବତାୟ ନମଃ। ମାବହ୍ୟାମି यत्र गच्छ अत्र गच्छ इह गच्छ इह तिष्ठ अत्र अधिष्ठानं कुरु मम पूजा गृहाण पूजा मे सन्तुष्टो भव यद्यर्थे क्रियते पूजां तत्कार्यं सफलं कुरु। ବର୍ତ୍ତମାନ ପୁଷ୍ପାଞ୍ଜଳି ଦିଆଚାଲିଛି ତ। पादासनं समर्पयामि नमः। पुष्पाणि वोषठे, पुष्पाणि वोषठे, पुष्पं समर्पयामि नमः। धूप धूप स्वाहा, धूप स्वाहा, धूपं समर्पयामि। दीप स्वाहा, दीप स्वाहा, दीपं समर्पयामि। धूपदीपार्थे मितं पुष्पाणि वोषठे पुष्पं समर्पयामि नमः। पञ्चामृतस्नानं समर्पयामि। ॐ दुधं दधि घृतं चैव मधुसंयुत शर्करं। ପଞ୍ଚାମୃତ ହେଇଥିଲା, ଏବେ ପଞ୍ଚାମୃତ सर्वकर्मानुदाहृतं। ॐ पयो पृथिव्यां पयोषधिषु पयो दिव्यन्तरिक्षे पयोधा पयोस्वति प्रतिशः सन्तु मेऽहं। ॐ आभूष्टामयर्भुवो स्थान ऊर्ध्वे दधाचनो मयिरोणाय चक्षुषे जो भो शिवो तमोरस तस्य भाजयते हनः तस्मात्। धेनुमुद्रा महामुद्रा नैवेद्यं समर्पयामि। वृक्षणं प्रोक्षणं चैव ताडनं चापगुण्ठनं धेनुमुद्रा महामुद्रा नैवेद्यं समर्पयामि। नैवेद्यं समर्पयामि नमः। नैवेद्यं समर्पयामि। ओ आ श्रियं देहि त्वमेव च स्तोत्रं च देहि मे गणनायक शतमे स्वायनाय स्वासुमाय स्वागनाय स्वापनाय। नैवेद्यं समर्पयामि नमः। मुखे आचमनं समर्पयामि। मुखे आचमनं समर्पयामि। ग्रासमुद्रां प्रदर्शयते। पूजाकर्माणि पञ्चोपचारे पूजाकर्माणि छिद्रमस्तु आवहनादिदशमुद्रं प्रदर्शयते। नमस्कार कुर्वन्तु। ॐ हिरण्यगर्भगर्भस्थं हेमबीजं विभावसु अनन्तं पुण्यफलदं मतसन्ति प्रदर्श मे। आकाशं पत्तं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारं केशवं प्रति गच्छति। पूजाकर्माणि अच्छिद्रमस्तु शुभं भवतु। झोल टोकिए कोई ना। ଏଇଠି ହାତ ବୋଳି ଦଉଛି ମଗର ପାଣି। ଏଇଠି ଭାଇନା ହାତ ଧୋଇବ, ଏଇ କଂସାଟା ଦେଇଛି। ହଁ, ମୁଁ ତ ହାତ ଟୁଆଲଟା ହେଲେ ମୁଁ ପୋଛିଦେଲି, ଆଉ ଭଲ ଟୁଆଲଟେ ହେଇଛି ଆଉ। 2 ଟଙ୍କିଆ ଅଛି ତ। ହଁ, 2 ଟଙ୍କିଆ ଦିଅ, ଦିଅ, ଦିଅ। ଟଙ୍କାକିଆ ତ କୋଉଠୁ କୋଉଠୁ ମିଳୁଛି। ଟଙ୍କିକିଆ କଏନ୍ ନଥିଲା ତ 2 ଟଙ୍କିଆ ଦେଲି ଆଉ। विष्णुर्विष्णुर्विष्णुः गङ्गेश्च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्धौ कुरु कुरुक्षेत्रे गय गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि अद्य एषतेः घटदेवाय पूजा कर्माणि जगन्नाथ सुभद्रा देवीभ्यः पूजा कर्माणि आयतदि नवग्रह पूजा कर्माणि होम कर्माणि सङ्कल्पमहं कुर्व्य। टिक्के पाण्डः। ॐ नमः श्री विष्णुर्विष्णुर्विष्णुः शुक्लां वरधर विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायते सर्वविघ्नं प्रशान्ते स्मृते सकलकल्याणं भाद्रं यत्र जायते पुरुषं तमत्तं भजामि शरणं हरि। शङ्ख चक्र गदा पाणि द्वारका नीलच्युतः गोविन्दो पुण्डरीकाख्यो रक्ष मां शरणागतः। କହିଲେ। ॐ नमः श्री विष्णुर्विष्णुर्विष्णुः अद्य पुण्याहानि विशिष्ट भूपदेशु मङ्गलतम मासोतम मासनमासु माघमासु शुक्लपक्षु द्वितीयां तिथु एषितधातनवस्थेषु रोहिणीनामधनक्षेत्रे वृषे शिवास्करे मकरसि चन्द्रमसि यथातन भौमादि ग्रह जोग लग्न कर्ण मुहूर्तकांशकेषु ये पृथिव्यां जम्बूद्वीपे भारतवर्षे उत्कलप्रदेशे एकाम्रक्षेत्रे यथातन अवस्थेषु एषतेः नागसूत्र गीताञ्जलि। ଶକୁନ୍ତଳା। आध्यात्मिक आधिभौतिक आधिदेवताति पापरिष्ठ खन्नार्थे वास्तु निवारते पूजा कर्माणि होम कर्माणि ସଂକଳ୍ପମହଂ କୁର୍ବ୍ୟ। ସେ ଗୁଆ ପଇସାଟାକୁ ହାତରେ ଧର, ଅଛି ତା ଭିତରେ ଗୁଆଟା ଦେଖିବ। ତଥୁ ସୁପ୍ତସ୍ୟ ଜ୍ୟୋତିଷାଂ ଜ୍ୟୋତିରେକଂ ତନ୍ମେ ମନଃ ଶିବ ସଂକଳ୍ପ ଛିଦ୍ରମସ୍ତୁ ଶୁଭಂ ଭବତୁ। ଆଉଥରେ ପକାଅ। ଶୁଭಂ ଭବତୁ ଅସ୍ମିନ୍ ସଂକଳ୍ପିତେ କର୍ମଣି ସିଦ୍ଧିରସ୍ତୁ। ଗୁଆ ପଇସା ମୋତେ ଦିଅ ମୁଣ୍ଡରେ ମାରିକି। ହଁ। ମୋ ହାତକୁ ଦିଅ, ଠାକୁରଙ୍କୁ ପ୍ରଣାମ କର। ଓମ୍ ନମୋ ବୈ ବ୍ରହ୍ମଦେବାୟ ଗୋ ବ୍ରହ୍ମଣ୍ୟ ହିତାୟ ଚ ଜଗଦ୍ଧିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। नमस्तन्ताय सहस्रमूर्ते सहस्रपादाख्य शिरोरुहावे सहस्रनाम्नै पुरुषाय शाश्वते सहस्रकोटि जुगधारणे नमो नमः। ओम कायेन वाचा मनसेन्द्र वा वृद्धात्मा वा प्रकृते स्वभावात् करोमि यद्यत् सकल परस्मै नारायणविति समर्पयामि। ओम जगतानन्दकन्दाय प्रणतार्तिहराय च नीलाचल निवासाय जगन्नाथाय ते नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। दारुब्रह्मस्वरूपाय दारुब्रह्मस्वरूपाय श्री जगन्नाथ बलदेव सुभद्रा देवीभ्यो सुतचक्रस्य चतुर्धामूर्तये नमः। मावह्यामि अत्रागच्छ इहागच्छ तिष्ठ अत्राधिष्ठानं कुरु मम पूजा गृहाण पूजा मे सन्तुष्टो भव यद्यर्थे क्रियते पूजां तत्कार्यं सफलं कुरु। आसनं समर्पयामि नमः। पादासनं समर्पयामि नमः। पादासनं समर्पयामि। ଏଇଟା ନବଗ୍ରହ ପୂଜା ହେଉଛି ତ ଆମର। ଏଠି କଳସ ବସୁଛନ୍ତି ଆଉ ଏଠି ନବଗ୍ରହ ଅଛନ୍ତି ଆଉ ସେଇଠି ପୁଷ୍ପାଞ୍ଜଳି ଦିଆହେଉଛି ଆଉ। समर्पयामि नमः। गन्धं नमः गन्धं समर्पयामि। पुष्पाणि गोष्ठे पुष्पं समर्पयामि नमः। धूप स्वाहा धूपं समर्पयामि। दीप स्वाहा दीपं समर्पयामि नमः। धूपदीपार्थे मितं पुष्पाणि गोष्ठे धूपदीपार्थे मितं पुष्पाणि गोष्ठे। ॐ वृन्दायि तुलसी देव्यै प्रियायि केशवस्य च विष्णुभक्तप्रदे देवै सत्यवते नमो नमः। महाप्रसाद जननी सर्वसौभाग्यवर्धिनी आधिव्याधि हरे नित्यं तुलसी त्वं नमस्तुते। तुलसी मञ्जरीं समर्पयामि नमः। पञ्चामृत। ଆପଣମାନେ ତ ସମସ୍ତେ ଦେଖୁଥିବେ, ହିରୋଇନଟା ପୁରା ଆଗରେ ବସିଛି, କ୍ୟାମେରା ସାମ୍ନାରେ ହିରୋଇନ ପୁରା ବସିଛି। ଆଉ କ'ଣ କରିବି, କ୍ୟାମେରା ସାମ୍ନାରେ ତ ମୋତେ ବସିବାକୁ ପଡ଼ିବ। ମଝିରେ ମଝିରେ ଟିକେ ଭିଡ଼ିଓଟା ବନ୍ଦ ନ କଲେ ତ ବହୁତ ଲଙ୍ଗ ଭିଡ଼ିଓ ହେଇଯିବ ନା, ତ ସେଥିପାଇଁ ଏଟା ବି ବହୁତ ଲଙ୍ଗ ହେଇଛି। ତ ଆଉ ବେଶୀ ଲଙ୍ଗ ମୁଁ ଆଉ କଲିନି, ଆପଣମାନେ ଦେଖିବେନି ନା, ସେଥିପାଇଁ ମୁଁ ଏତିକି ଲଙ୍ଗ କରୁଛି। ଆଉ ପୂଜାଟା ତ ଦେଖିବାକୁ ପଡ଼ିବ ନା ଆପଣମାନଙ୍କୁ। पञ्चोपचारि पूजकर्माण्यच्छिद्रं ଆମର ବର୍ତ୍ତମାନ ହୋମ ପାଇଁ ପ୍ରସ୍ତୁତ ହେଇଗଲା। ହୋମ କରାହବ। ଏଇ ବାଲି ବି ରେଡ଼ି ଆଉ ହୋମ କାଠ ବି ଦିଆହେଲା। ହୋମ ହବ ଏଇନା ଆଉ। ଅଗ୍ନିକୁ ପ୍ରଣାମ କରନ୍ତୁ। ଓମ୍ ଅଗ୍ନି ପ୍ରଜ୍ୱଳିତଂ ବନ୍ଦେ ଜାତବେଦ ହୁତାଶनं ସୁବର୍ଣ୍ଣ ବର୍ଣ୍ଣମମलं ଧାତାର ବିଶ୍ୱଥମୁଖಂ। ଓମ୍ ଏଷୋ ଦେବ ପ୍ରତିଶୋ ସର୍ବା ପୂର୍ବୋ ଜାତ ସୌଗର୍ଭନ୍ତ ସଏବ ଜାତ ସଦୃଶ୍ୟମାନା ପ୍ରତ୍ୟଙ୍ଗନା ତିଷ୍ଠତେ ବିଶ୍ୱଥମୁଖ। ଘିଅ ପକେଇବା ପାଇଁ ଭାଇନା ଆଣିନ। अग्रे अग्र मध्ये मध्यं मूले मूलं समर्पयामि। स्वाहा इदं प्रजापतये पूर्वाधारः। ओमिन्द्राय स्वाहा इदमिन्द्राय सतेः पश्चिमाधारः। ॐ सोमाय स्वाहा इदं सोमाय सतेः उत्तराधारः। ॐ अग्नये स्वाहा इदं अग्नये सतेः दक्षिणप्रभाते। ॐ गणनं त्वा गणपतिगुं हवामहे प्रियनं त्वा प्रियपतिगुं हवामहे निधिनं त्वा निधिपताः। इदं वरुणाय नवग्रहेभ्यो स्वाहा इदं नवग्रहेभ्यो इन्द्रादस्तिकपालेभ्यो स्वाहा इदं दस्तिकपालेभ्यो ग्रामदेवतायै स्वाहा इदं ग्रामदेवतायै। एहो मे सन्तुष्टो भव अस्माकं बलदो भव यद्यर्थे क्रियते होमं तत्कार्यं सफलं कुरु। ॐ त्रयों जवाकुसुमसङ्काशं कश्यपेयं महादुतिं दन्तारि सर्वपापघ्नं प्रणतस्मि दिवाकरम्। ॐ दिवाकराय विद्महे प्रभाकराय धीमहि तन्नो सूर्य प्रचोदयात्। स्वाहा इदं रं रवि महाग्रहाय रं रवि महाग्रहाय स्वाहा इदं रवि महाग्रहाय रं रवि महाग्रहाय साई देवताय प्रत्यय देवताय एहो मे सन्तुष्टो भव स्वाहा। इदं रं रवि महाग्रहाय चं चन्द्र महाग्रहाय स्वाहा। इदं चन्द्र महाग्रहाय चं चन्द्र महाग्रहाय स्वाहा। इदं चन्द्र महाग्रहाय स्वाहा। इदं बृहस्पति महाग्रहाय बृं बृहस्पति महाग्रहाय स्वाहा। इदं बृहस्पति महाग्रहाय बृं बृहस्पति महाग्रहाय सादेवताय प्रत्यदेवताय ये होमे सन्तुष्टो भव स्वाहा। इदं बृहस्पति महाग्रहाय सुं शुक्र महाग्रहाय स्वाहा। इदं शुक्र महाग्रहाय सुं शुक्र महाग्रहाय स्वाहा। इदं शुक्र महाग्रहाय सुं शुक्र महाग्रहाय साईदेवताय ओं प्रत्यदेवताय स्वाहा। इदं शुक्र महाग्रहाय सं शनिश्चर महाग्रहाय स्वाहा। इदं शनिश्चर महाग्रहाय सं शनिश्चर महाग्रहाय स्वाहा। इदं शनिश्चर महाग्रहाय सं शनिश्चर महाग्रहाय साईदेवताय प्रत्यदेवताय स्वाहा। इदं सं शनिश्चर महाग्रहाय रं राहु महाग्रहाय स्वाहा। इदं राहु महाग्रहाय रं राहु महाग्रहाय स्वाहा। इदं राहु महाग्रहाय रं राहु महाग्रहाय साईदेवताय प्रत्यदेवताय स्वाहा। इदं राहु राहु महाग्रहाय किं केतु महाग्रहाय स्वाहा। इदं केतु महाग्रहाय किं केतु महाग्रहाय स्वाहा। इदं केतु महाग्रहाय किं केतु महाग्रहाय साईदेवताय प्रत्यदेवताय ये होमे सन्तुष्टो भव स्वाहा। इदं किं केतु महाग्रहाय ओम आदित्यादिनव ग्रहपत्नी भ्यो स्वाहा। इदं ग्रहपत्नी देवाय स्वाहा। इदं जगन्नाथदेवाय बलदेवाय स्वाहा। इदं बलदेवाय सुभद्रादेवी स्वाहा। इदं सुभद्रादेवी सुदर्शनचक्राय स्वाहा। इदं सुदर्शनचक्राय नीलचक्राय स्वाहा। इदं नीलचक्राय पतितपवनबाणाय स्वाहा। इदं पतनबाणाय अरुणस्तम्भाय स्वाहा। इदं अरुणस्तम्भाय नविषपवत्साय स्वाहा। नविषपवत्साय कल्पवृक्षाय स्वाहा। इदं कल्पवृक्षाय स्वाहा। इदं महालक्ष्मीदेवी लोकनाथ देवाय स्वाहा। लोकनाथ देवाय पावक संचालेश्वरा संचालेश्वराय वटगणेशाय स्वाहा। वटगणेशाय वाटमंगलाय स्वाहा। वाटमंगलाय क्षीरसमुद्राय स्वाहा। क्षीरसमुद्राय रोहिणीकुंडाय स्वाहा। रोहिणीकुंडाय कोइलीवैकुंठाय स्वाहा। कोइलीवैकुंठाय जगन्नाथ क्षेत्रस्थ सर्वेभ्यो देव सर्वादिभ्यो यो मे सन्तुष्टो भव। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमेव बन्धनात् मृत्युर्मुक्षीमः। ଆପଣମାନେ ତ ଦେଖୁଥିବେ ହୋମ ତ ଚାଲୁଛି ଆଉ। शिवाय महादेवाय राजाधिराजाय लिंगराजदेवाय शिवना ଆଜିକୁ ଫ୍ୟାନକୁ ବୋଲିଲା। ମୁକ୍ତେଶ୍ୱରାୟ ସୁଦ ମୁକ୍ତେଶ୍ୱରାୟ। ସେ ଭିତରେ ମୁଁ ଗୋଟେ ନୋଟିସ୍ କଲି ମନୁକୁ ଆମ ଫ୍ୟାନ୍ ବୁଲୁଛି। ଗୋକର୍ଣ୍ଣେଶ୍ୱରାୟ ସୁଦ ଗୋକର୍ଣ୍ଣେଶ୍ୱରାୟ ନାଗେଶ୍ୱରାୟ ସୁଦ ନାଗେଶ୍ୱରାୟ ଅନନ୍ତ ବାସୁଦେବ ଅନନ୍ତ ବାସୁଦେବାୟ ଦରବାସିନୀ ଦେବୀ ସୁଦ ଦରବାସିନୀ ଦେବୀ ରାଧା ବଲ୍ଲଭ ରାଧା ଫ୍ୟାନ୍ ଶୋଇଦିଏନି, ବଟ୍ ଫ୍ୟାନ୍ ମନକୁ ଚାଲୁଛି। ମାନେ ଏଇ ଯୋଉ ହୋମ ହଉଛି ନା, ସେ ନିଆଁ ଧାସ ବାଜୁଛି, ଫ୍ୟାନ୍ଟା ମନକୁ ବୁଲୁଛି। ମେଘେଶ୍ୱରାୟ ସୁଦ ମେଘେଶ୍ୱରାୟ ନିଶ୍ଚିତେ ଚକ୍ରେଶ୍ୱରାୟ ସୁଦ ଚକ୍ରେଶ୍ୱରାୟ ଏହୋ ଏକମ କ୍ଷେତ୍ରସ୍ଥ ସର୍ବେଭ୍ୟୋ ଦେବେଭ୍ୟୋ ସର୍ବ ଆଉ ଦରକାର ହବ। ସୁଇଚ୍ ଆଉ ଦେବାକୁ ପଡ଼ିବନି, ସେ ଫ୍ୟାନ୍ ମୁଁ କହୁଛି ଫ୍ୟାନ୍ ସେ ଫ୍ୟାନ୍ ବୁଲୁଛି, କିନ୍ତୁ ମୁଁ ଅନେଇଲା ସେ ଫ୍ୟାନ୍ ତାର ମନ ବୁଲୁଛି। ସେ ଏତେ ଜୋରେ ଫ୍ୟାନ୍ ବୁଲୁଛି, ବିଶ୍ୱାସ କର, ପୁରା ଘାଇଁ ଘାଇଁ ହେଇକି ଫ୍ୟାନ୍ ବୁଲୁଛି। ଫ୍ୟାନ୍ ସୁଇଚ୍ ଦେଲେ ଯେମିତି ବୁଲେ, ସେମିତି ପୁରା ବୁଲୁଛି ଫ୍ୟାନ୍। ହୋମରେ ହୋମ ନିଆଁ ହଉଛି ତ, ସେ ଧାସ ବାଜିକି ବୁଲୁଛି ମନକୁ ଫ୍ୟାନ୍। ऊर्ध्वगोवर्धन रखे वासुदेव जगद्गुरु यज्ञ सकृत शङ्ख पृष्ठे च सरसीरुह वामपार्श्वे गदा रखे दक्षिण च सुदर्शन भक्तिन्दुकुण्डाचार्यं ब्रह्मणं पतवामन यजमानं सपत्नीकं पुण्डरीक्यं क्षणवतु उपविष्ट पूजे विप्रा खनदेवाय देवाय दिल्लेश्वराय सुरेश्वराय विश्वेश्वराय स्वयं विश्वेश्वराय एहो मे सन्तुष्टो भव। मणिनागेश्वर देवाय श्री मणिनागेश्वर देवाय बालिकपिलेश्वर देवाय श्री बालिकपिलेश्वर देवाय मंगलाय स्वयं मंगलाय विमलाय स्वयं विमलाय चर्चिकाय स्वयं चर्चिकाय भगवती स्वयं भगवती तारातारिणी स्वयं तारातारिणी तारिणी देवी स्वयं तारिणी देवी हिंगुलाय स्वयं हिंगुलाय सरलाय स्वयं सरलाय संतोषी देवी स्वयं संतोषी देवी वस्तुपुरुषाय स्वयं वस्तुपुरुषाय स्वयं वस्तुपुरुषाय स्वयं वस्तुपुरुषाय स्वयं वस्तुपुरुषाय स्वयं वस्तुपुरुषाय होमे सन्तुष्टो भव अस्माकं गुरुदेव भगवते होमं। तत्कार्यं सकलं कुरु स्वाहा। अग्नय वैश्वानराय बाबा अग्नि होमे ସନ୍ତୁଷ୍ଟ ଭବ। ବର୍ତ୍ତମାନ ଆଳତି ହେବ, ପୁଷ୍ପାଞ୍ଜଳି ଦିଆହେବ। ସେଥିପାଇଁ ମୁଁ କ୍ୟାମେରା ଅନ୍ କରିଦେଇକି ସେଠିକି ପଳେଇଲି। ଯଜମାନ କଲ୍ୟାଣମସ୍ତୁ କଲ୍ୟାଣମସ୍ତୁ। ଶିଳ୍ପ ଉପରଟା ଭଲ ନା ଏଇଟା ଭଲ? ଶିକୃପଟା ଭଲ। ଏଇଟା ଦିଅ ତାନେ। ଦେଖିଛ କର୍ପୂର, ଏ କର୍ପୂର ନା ମହମବତୀ ଦଉଛନ୍ତି କେଜାଣି? କଣ କରିବା, ଯାହା ଆଉ କଣ ଚେଞ୍ଜ କରିବ ସେ ଯାହା। କର୍ପୂର ଆଳତି ହେବ ବର୍ତ୍ତମାନ। ସୋମବାରର କେତେ ଥର ନେଲା ପରେ ସେ ଭାଇନା କହିଲେ ତୁ କର୍ପୂର ଧରିକିନା ଯୋଉ ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे शिवं शिवानि सहितं नमामि। कर्पूरपुरेण मनोहरेण सुगन्धपात्रमुपसंसितेन प्रदीपभासा सहस्रावतेन न्यासोऽयं जगदीशरक्ष मन्दारमूले मदनाभिरामं गोपालदेव पूर्णचन्द्रवैघ्नेशनारायण कृष्ण विष्णु निरासोऽयं जगदीशरक्ष। ओम कश्यपस्य त्रायशं जमलग्निस्त्रायशं देवानास्त्रायशं सर्वस्त्रायशं मेधाय स्वाय बलाय वर्चसे भट्टदेवताभ्यो कर्पूरारत्रिकं समर्पयामि। जगन्नाथ सुभद्रादेवीभ्यो कर्पूरारत्रिकं समर्पयामि। अग्निदेवाय कर्पूर समर्पयामि। सर्वेभ्यो देवेभ्यो सर्वादेवेभ्यो कर्पूरारत्रिकं समर्पयामि नमः। शीतलीकरणं कुर्याते, शीतलीकरणं कुर्याते। आचमनीयं समर्पयामि। ତିନିଥର ଆଳତି ନିଅନ୍ତୁ। ଦେଖି ହାତ ଟିକେ ଦିଶିଲେଣି? ହଁ, ଠିକ ଅଛି, ଠିକ ଅଛି। ଥରେ ଏଠିକି ପକେଇ, ଥରେ ସେଠିକି ପକେଇ ହେଲା। ହଁ, ଟିକେ ପୁରା ଦୁବ ଭିତରେ ପୁରା ଦୁବ ଭିତରେ ଆମ୍ବ ଡାଳ ଆଉ ବାଲି। ଓମ୍ ଖର୍ବାସ୍ଥୂଳଂ ତନୁଂ ଗଜେନ୍ଦ୍ରବଦନଂ ଲମ୍ବୋଦରଂ ସୁନ୍ଦରଂ ପ୍ରସନ୍नं ବଦनं ଧୁଲୁବ୍ଧମଧୁପବ୍ୟାଲୋଳଗଣ୍ଡस्थलं दन्ताघातविदारितारुधरे सिन्दूरे शोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिपदं कामदं। ॐ आयुर्देजसो देहि श्रियं देहि त्वमेव च पुत्र पौत्रं प्रपौत्रं च देहि मे गणनायक। ॐ जस्य लोम्नि स्थिता मेघा सिन्धुसागर निम्नगा। ବର୍ତ୍ତମାନ ପୁଷ୍ପାଞ୍ଜଳି ଦିଆହେଉଛି। ତସ୍ମୈ ତନେ ନମଃ। ଓମ୍ ସୂର୍ଯ୍ୟ ସୁମଙ୍ଗାର କଙ୍ଗୋ ଜୀବ ଭୃଗୁ କିରା ହବ କେତୁରେ ତେ ପ୍ରେଚ୍ଛନ୍ତୁ ସମାଇର୍ବକ ଅମୃତମ୍। ଓମ୍ ଇନ୍ଦ୍ରାଦୟା ସୁରା ସର୍ବେ ନାନାଳଙ୍କାର ଭୂଷିତା ଅଭିଷ୍ଟ ଫଳଦୟା ସନ୍ତ୍ୟାଦିକି ପାଲା ପାନ୍ତୁ ମାଂ ସଦା। ଓମ୍ ସ୍ଥାନେଶ୍ୱରୀ ନମସ୍ତୁଭ୍ୟଂ ସର୍ବସୌଖ୍ୟ ପ୍ରଦାୟିନୀ ସ୍ଥାନ କାମ ପତେ ନିତ୍ୟଂ ସଦା ମଙ୍ଗଳକାରିଣୀ। ଓମ୍ ଗଣାନାଂ ତ୍ୱା ଗଣପତିଗୁଂ ହବାମହେ ପ୍ରିୟନାଂ ତ୍ୱା ପ୍ରିୟପତିଗୁଂ ହବାମହେ ନିଧିନାଂ ତ୍ୱା ନିଧିପତିଗୁଂ ହବାମହେ ବସୁ ମମଃ। ଏଷତେ ଘଟ ପୂଜିतो ଦେବତାଭ୍ୟो ତବ ଅଭୟପଦ ଯୁଗଲେ ଦୁର୍ବାବଦ୍ରାକ୍ଷତ ସଚନ୍ଦନ ମନ୍ତ୍ର ପୁଷ୍ପାଣି ପୁଷ୍ପାଞ୍ଜଳିଂ ସମର୍ପୟାମି। ଓମ୍ ନୀଳାଦ୍ରौ ଶଙ୍ଖ ମଧ୍ୟେ, ଏଠି ପକେଇଥାନ୍ତୁ, ଏଠି ପକେଇବେ। ଓମ୍ ନୀଳାଦ୍ରौ ଶଙ୍ଖ ମଧ୍ୟେ ଶତଦଳ କମଲେ ରତ୍ନସିଂହାସନସ୍ଥଂ ଧରନ୍ତୁ ସର୍ବାଲଙ୍କାରଯୁକ୍तं ନବଘନ ରୁଚିରं ସଂଯୁକ୍तं ଚାଗ୍ରଜେନ ଭଦ୍ରାୟାं ବାମଭାगे ରଥଚଳଯୁକ୍तं ବ୍ରହ୍ମରୁଦ୍ରନ୍ଦୁ ବନ୍ଦ୍ୟं देवानां सारमेशं स्वजन परिवृतं ब्रह्मदारुं स्मरामि। ॐ द्रव्याशोभितलङ्गलं समुचलं कादम्बरी चञ्चलं रत्नाढ्याम्बरकुण्डलं भुजबलै रक्रान्तभूमण्डलं वज्राभामरचरुगण्डजुगलं नागेन्द्रचूडोज्ज्वलं सङ्ग्रामे चपलं शशाङ्कधवलं श्रीकामपालं भजे। नानाभूषणभूषिता सुमनसा मानन्दकल्लोलिनीं फुलिन्दिवरनीललोलनयन श्रीरामकृष्णानुजं नाना उत्सवदायिनी विजयिनी त्रैलोक्यसम्मोहिनीं। देवी त्वं भव दुःखदाह समनि देवी सुभद्रं भजे। ओम सहस्रार सुदर्शन चक्रं दुष्टं तापय तापय दुरितं हन हन पापं दह दह रोगं मर्दय मर्दय आरोग्यं कुरु कुरु हुं फट् स्वाहा। एषते जगन्नाथदेवाय बलदेव सुभद्रा देवेभ्यो सचन्दन मन्त्र पुष्पाणि पुष्पाञ्जलिं समर्पयामि। मुण्ड्यामरन्तु। अमन्त्रहीनं क्रियाहीनं भक्तिहीनार्थ पूजितं यत् पूजितं मया देवो परिपूर्णं तदस्तु मे। आवाहनं मुण्डिया मारिବା ଏଇନା। न जानामि तवार्चनं पूजां चैव न जानामि क्षमस्व परमेश्वर। ओम कायेन वाचा मनसेन्द्रियैर्वा वृद्धात्मना प्रकृति स्वभावात् करोमि यद् सकल परिस्मै नारायणेति समर्पयामि। ओम जन्तुदेव गणा सर्वे पूजा माता पार्थिव इष्ट भोग पुनराय गमना च घटे देवताभ्यो गणपति देवाय सुस्थान गच्छ। हे सते हे वरुण देवाय सुस्थान गच्छ। आदित्यादि नवग्रहेभ्यो सुस्थान गच्छ। हे सते इन्द्र दस्तिपालेभ्यो सुस्थान गच्छ। हे सते ग्राम देवताय सुस्थान गच्छ। जगन्नाथ बलभद्र सुभद्रा देवेभ्यो सुस्थान गच्छ। एठी पकान्तु अग्नये समुद्रं गच्छ। ओम स्वस्ति बुधासवाः स्वस्ति पुंसं विश्वदेवा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति स्वस्ति स्वस्ति। तले पकान्तु। पुण्यं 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 विष्णु विज्ञापयम् उचिताभ्यं शुभं भवतु। राघव शान्तरतु मंगलतु मासो मासन मासो माघो मासो शुक्लपक्षो द्वितीयं तिथि सतेः नागसगोत्र सहस्रनाम नागसगोत्र सहस्रनाम शकुन्तला दिव्या सते पतये नर हरिदेव शर्म सतेः इतिमुग्धा रीतिमुग्धा दिव्या कर्णकाय जामातु सतेः चिकु चिकु नाम जामातु सतेः रीतिमयी रीतिमयी नाम कनिष्ठ कर्णकाय ଭାଇନା ପୁଣି ନାଁ ଭୁଲି ଯାଉଛନ୍ତି। ଆମ ଦି ଭଉଣୀଙ୍କର ଗୋଟାଏ ନାଁ ତ ସେମ୍, ପୂଜା କର୍ମାଣି ତ ନାଁ କାହାର ମନେ ପଡ଼ୁନି। आदित्यादि नवग्रह पूजा क्रमाणि स्वस्ति संकल्प क्षेत्रमस्तु शुभं भवतु। अस्मिन् संकल्पित कर्मणि सिद्धिरस्तु। ହାତରୁ ବଟୁ କରି ଦିଅନ୍ତୁ। ଆଉ ଟିକେ କ୍ଷୀର କାଇଁ ଅଗ୍ନି ଶାନ୍ତି କରିବା ଦେଖି। ମୁଁ ଟିକେ ପଞ୍ଚାମୃତ ଟିକେ ସିଞ୍ଚି ଦେବି ଆଉ ଏଇଟା ଟିକେ ସିଞ୍ଚି ଦେବି। ଗୁଡ଼ଟା ମା ଗୁଡ଼ଟା ଟିକେ କଞ୍ଚା କ୍ଷୀର ସେ ଯେଉଁ ହୋମ ହେଉଥିଲା ତା ଦେହରେ ଢାଳିଲେ ତ। ଶୁଖିଲା ଗୁଡ଼ ଗୋଟେ ଆଣିକି ରଖିଦେବା, କ'ଣ ଏଟା ବିଲାସ ଗୁଡ଼। କଞ୍ଚା କ୍ଷୀର ହେଇ ଢାଳିଲେ। ଶାନ୍ତି ଶ୍ୟାମା ଶାନ୍ତି ଶାନ୍ତିରେବ ଶାନ୍ତିରସ୍ତୁ ଅଗ୍ନୟ ଶାନ୍ତିରସ୍ତୁ ସିଦ୍ଧିରସ୍ତୁ। ଆଥର ଏଇ କଳା ତ ସେ କହିଥିଲା କି ମୁଁ ତ କଳା ମୁଁ ତ କଳା, ତୁ କଳା ଲଗେଇବି। ମୁଁ ଆଉ କଣ କଳା ଲଗେଇବି? ଭାଇନା କଳା ମରା ହବ ମୁଣ୍ଡରେ କଳା। କଲନି। ବସୁଧାରା ହଁ। ବସୁଧାରା ଏଇଠି ଏଇ ଶାନ୍ତି ହୋମରେ ଏଇ ଉଲାଘର ହେଲା। ଆଉ କରିକି ଆଉ ଯାଇ ଦିଆ ହେଇଥିଲା କି? ହଁ ନା, ମତେ କହିଲା ପୁରା ନବଗ୍ରହ ପୂଜାର। ଦେଖ ପଞ୍ଚାମୃତ ଟିକେ। ନବଗ୍ରହ ପୂଜା ହେଇବା ଚିହ୍ନ ଦେଖାହଉନି। ଓହୋ, ସେଠି ଲଗେଇଛି ନା? ହଁ, ମୁଁ କହିଲି କାହିଁ କିଛି କଲନି ମୁଁ କାହିଁକି? ବସୁଧାରାଟା ନୂଆ ଘର ଯଦି ପ୍ରତିଷ୍ଠା ହଉଛି କି ଆମେ ନୂଆ ଘରକୁ ନା, ଯାଉଛେ ଇଏ ବି ଦେଇଥିଲେ, ପଞ୍ଚାମୃତ ଛୋଟ ଭାଇନା ବି ପାଇବା। ଦେଇଥିଲେ। ହୁଁ। ମୁଁ କହିଲି ଏଇଠି ଛୋଟା ଭାଇନା ଦେଇଥିଲେ, ଭାଇନା ଯଦି ଏଇଠି ଦେଇଥିଲେ ମୁଁ ନାଇଁ ଦେବି। ଯଦି ଦେଇଥିବେ ପ୍ରଥମେ ଆସିଥିବେ ତେବେ। ସିଏ ପ୍ରଥମେ ଦେଇଥିଲେ। ହଁ, ଏ ନୂଆ ଆସିଥିବ, ଆମେ ଧରାଯାଉ କିଏ ଗୋଟେ ଘର ଛାଡ଼ି ଦେଇଛି, ଆମେ ସେଠି ନୂଆ ଗଲେ। ସିଏ ଛାଡିକି ଗଲେ ଆମେ ନୂଆ ଏଇଠୁ ଆଇଲେ ପୂଜା ବନ୍ଦ ହେଲା, ସରିଗଲା ପୂଜା। ଯଦି ଆପଣମାନଙ୍କୁ ମୋ ଭିଡ଼ିଓ ଭଲ ଲାଗିଥାଏ ନିହାତି କମେଣ୍ଟ ବକ୍ସରେ ଜଣାଇବେ। ଯାଉଛି।